हरे कृष्ण। श्रीमन्नारायणीयं दशकम् 89। रामा जाने जाने यदिह तव भक्तेषु विभवो न सद्यः सम्पद्यः तदिह मदकृत्वा दशमिनां प्रशान्तिं कृत्यैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीये च्युतिकथा सद्य प्रसादरुषितान् विधिशङ्करादीन् केचिद् विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या स्पष्टं वृकासुरवुदाहरणं किलास्मिन् शकुनिजः स तु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरं स च दिदेश गिरीशमुपासितुं न तु भवन्तमबन्धुमसाधुषु तपस्तत्त्वा घोरं स खलु कुपितः सप्तमदिने शिरश्चित्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करदानेन निधनं जगन्नाथाद्वव्रे भवति विमुखानां क्व शुभधीः मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोऽथ रुद्रं दैत्याद्भीत्यास्मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तमुद्वीक्ष्य शर्वं दूरादेवाग्रतस्त्वं पटुवटुवपुषा तस्थिषे दानवाया भद्रं ते शाकुनेया भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदोक्तौ तव किमु न करोष्यङ्गुलीमङ्गमौळौ इत्थं त्वद्वाक्यमूढः शिरसि कृतकरः सोपतच्छिन्नपातं भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन्नधिकसत्त्वतां वेदितुम् अयं पुनरनादराद् उदितरुद्धरोषे विधौ हरेऽपि च जिहिंसिषौ गिरिजया धृते त्वामगात् सुप्तं रमाङ्कभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पदेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिव भूषणमित्यवादीः निश्चित्य ते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरादधिरे विमोक्षं त्वामेवमच्युत पुनश्च्युतिदोषहीनं सत्वोच्च एकतनुमेव वयं भजामः जगत्सृष्ट्यादौ त्वां निगमनिवहैर्विन्दिभिरिव स्तुतं विष्णो सचित्परमरसनिर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परितापश्रान्त्यै पवनपुरवासिन् परिभजे। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।